सर्वरो यद् ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नव ओषधीभ्यः नमो वचे नमो वचस्पदये नभो विष्णवे बृहते करोमि ॐ शान्तिः गुरुराजभट्टभद्र व्याख्यान सिंहासनारूढ़ श्रीमद्राजाधिराज श्रीम्छरावती शंकराचार्य श्रीम्ज्जगद्गुशंक्य श्रीमद्घवेश्वर भरतीन्द्र प्रभो भोपरा संयमींद्रमूर्धारूढ़ गरुारूढ़ पावन बरबारू

श्रीमज्जगद्गुरु शङ्कराचार्य श्रीमद् राघवेश्वर भारतेन्द्र प्रभो भोपरा गोकर्णमण्डलाधीश्वर श्रीमज्जगद्गुरु शङ्कराचार्य श्री श्री राघवेश्वर भारती स्वामी महाराज की आनन्दमानन्दकरम् प्रसन्नज्ञानस्वरूपम् निदबोधरूपम् योगीन्द्रमीड्यम् भवरोगवैद्यं श्रीमद्गुरुम् नित्यमहं न गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् पर ब्रह्म तस्मै श्रीगुरवे नमः ॐ दीर्घतपमा म ते यो युगे अबामर्थै यदीनाम ब्रह्मा भवति सारथि यो वेद दौ स्वर प्रोक्त वेदांते ज प्रतिष्ठित तस्य प्रकृति लेनस्य ज परस इदं फलम मया देव स्थापितं बुरदस्तव तेन मे सुफलवाप्तिर्भवे जन्मनि जन्मनि सद्गुरवे नमः पूर्ण फलम समर्पयामि ಸರ್ವರು ನಮಸ್ಕಾರ ಮಾಡಿ ಆಸೀನರಾಗಬೇಕು ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ